ദകം അഞ്ച് വിരാട് പുരുഷോത്പത്തി വ്യക്തമവത് പ്രാക് പ്രകൃത പ്രക്ഷേ മാം ഗുണസാമ്യരുദ്ധ വികൃത ത്യീ ആഗതം നോ മൃത്യുശ तदामृतं च समभून्नाह्नो न रात्रे स्थितिस्तत्रैकस्त्वमशिष्यथा किल परानन्दप्रकाशात्मना कालः जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारति त्वयि तदा निर्लीनता मायु तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं भूयो एवं च द्विपरार्ध काल विगता वीक्षां सिसृक्षात्मिकां त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्य सहायक्रियाम् मायासन्निहितो प्रविष्टवपुषा साक्षीतिगीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापर कालादि प्रतिबोधिताथ भवता संजोदिता च स्वयं माया सा खलु बुद्धितमसृजद्योऽसौ महानुच्यते तत्रासौ तृगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् जीवेस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादक चक्रेस्मिन् सविकल्पबोधकमहं तत्त्वं तत्त्वम् महान् घल्वसौ सम्पुष्टम् त्रिगुणैस्तमोति बहुलं। विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृत दिशावातार्कपाश्यश्विनो विधुविधि श्रीरुद्रशारीरकान् भूमन् मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्यन्वितम् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत् പുനഃ തന്മാത്രം നഭസോ മരുത്പുരപത്തെ ശബ്ദോ ജനബല ശോമ തത സസർജിത വിഭോ സ്ഥോമാരുതം തസ്മാഹോഥരസം तोयं च गंधं महीं एवं माधव पूर्व पूर्व कलनादाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणा തഥേന്ദ്രിഗണദേശ്ചാത പൃഥങ്ോ കുർഭർമിധോ ദൈരമേഭി ത് നാവിധസൂക്തിർത്ത ഗുണസ്തൂനുവിശൻ ചേട്ടാ ശക്തിമുദീര്യതാ हैरण्यमण्डं व्यधा अंडं तखलु पूर्वसर्ष्टसलिले तिष्ठत सहस्रम् समा निर्भिंदन्यकृधाष्चा दुर्धषजगत्रूपं विरादाह्वयं साहस्रय करपादमूर्थ निशेष जीवात्मको निर्भादि मरलपुराधिरा सर्वा मयाद